श्रीसुब्रह्मण्य पञ्चरत्नम् षडाननं चन्दनलेपिताङ्गम् महोरसं दिव्यमयूरवाहनम् रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादश दिव्यनेत्रं त्रयीतनुं शूलमसीदधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोराहवाशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुदारशक्त्यायुधाशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चकमिदं पठतीह भक्त्या ब्रह्मण्यदेव विनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यदिष्टम् अन्ते स गच्छति मुदा गुहासाम्यमेव इति श्रीसुब्रह्मण्य पञ्चरत्नम्।